ஸ்ரீமதே ராமானுஜாய நமஹ. ஸ்ரீமதே நிகமாந்த மகாதேசிகாய நமஹ. ஸ்ரீ ரங்கநாத பாதுகா சஹஸ்ரம் பத்மராக பத்ததிஹி சப்ததசி. பிரபத்தே ரங்கநாதஸ்ய பாதுகாம் பத்மராகிணீம் பதைக நியதாம் தஸ்ய பத்மவாசாம் இவாபராம். பிரபத்தே ரங்கநாதஸ்ய பாதுகாம் பத்மராகிணீம் பதைக நியதாம் தஸ்ய பத்மவாசாம் இவாபராம். अतिवाङ्मनसं विचिन्त्य शौरेः पदरक्षे पदपद्मसौकुमार्यं परिपुष्यसि पद्मरागभासा पदवीमाहितपल्लवाम् इव त्वम्। पदपल्लवसङ्गिविप्रदीप्तैः अधिकोल्लासिभिरम्ब पद्मरागैः अनलेशयनं क्वचिन्मुरारेः अविसंवादयसीव पादुके त्वम्। विवृणोति रङ्गपतिरत्नपादुके त्वयि पद्मरागमणिपत्तदीशुभाम् निबिडोरु सङ्घटनपीठनक्षरन् मधुकैटभशत च पङ्कवासनाम् प्रतियन्ति रङ्गपति पादुके जनाः तव पद्मरागमणिरश्मि सन्ततिम्। अभिजग्मुषां त्वदनुभावखण्डितात् अगसञ्जयात् विगलिताम् असृज्जटाम् पश्यन्ति रङ्गेश्वर पादुके त्वां पौराङ्गना पर्षितरागबन्धाम् शृङ्गारयोनिर्ज्वलनस्य दीप्तैः अङ्गारजालैरिव पद्मरागैः अवैमि दोषाप गमस्य हेतुं तमोपहां संवृत पद्मरागाम् अशेषवन्द्यां मणिपादुके त्वां रङ्गेश सूर्योदय पूर्वसन्ध्याम् अवाप्य पादावनिरङ्गभर्तुः पादाम्बुजे पल्लव संस्तराभां त्वद्पद्मरागात् युतयो भजन्ते कालानलत्वं कलुषाम्बुधेर्नः। निसर्गसिद्धं मणिपादरक्षे देवस्य रङ्गा वसत प्रियस्य बालार्कवर्णा पदपद्मरागं त्वद्पद्मरागा पुनरुक्तयन्ति पदेन विश्वं मणिपादरक्षे पत्न्या समं पालयतो मुरारेः। यशपयोदौ परिकल्पयन्ति प्रवालशोभां तव पद्मरागाः। अर्चिष्मती काञ्चन पादरक्षे प्रस्तौति ते पाटलरत्नपङ्क्तिः। रेकारताङ्गस्य महप्रपञ्चं रङ्गेश पादाम्बुजमध्यभाजः। त्वयैव पादावनिशोनरत्नैः बालातपं नूनमुदीरयन्त्या पद्मापते पादतलप्ररूढं रेकाम्बुजं नित्यमबूधनिद्रम्। नित्यं निजालोकपतं गतानां श्रेयो दिशन्तीं श्रितपद्मरागां महीयसीं माधवपादरक्षे। पादरक्षे मन्यामहे मङ्गलदेवतां त्वाम्। देवस्य रङ्गरसिकस्य विहारहेतोः आत्मानमङ्घ्रिकमले विनिवेद्य पूर्वम् प्रायो निवेदयसि शोनमणिप्रकाशैः प्रत्यूष पद्मकलिकां पदरक्षिणि त्वम्। प्रत्यङ्मयस्य हविष प्रणवेन देवी प्रेक्षेपणाय परमार्थविदां मुनीनां प्राज्यां मुकुन्द चरणावनि पद्मरागैः पर्याय पावकशिकां भवतीं प्रतीमः। सम्पद्यते तव पदावनि पद्मरागैः प्रस्थानमाङ्गलिक होमहुताशन श्रीः। श्रीराहुतिर्भवति यत्र विकल्पगङ्गा रङ्गेश्वरस्य रुचिरा नकरश्मिधारा आमुञ्जताम् अरुणयावकपङ्कलक्ष्मीं शोणाश्मणां तव पदावनि कान्तियोगात् पद्मा सहाय पद पद्मनकाश्रयन्ते सन्ध्यानुरञ्जित सुधाकर बिम्बशोभां स्थाने तवाच्युत पदावनि पद्मरागाः तेजोमया प्रशमयन्ति तमो मदीयम्। चित्रं तदेतदिह यज्जनयन्ति नित्यं रागात्मकेन महसा रजसो निवृत्तिं। पद्माकरान्तर विकासिनि रङ्गभर्तुः पीत्वा पदावनि मधूनि पदारविन्दे शोणोपलद्युतिमयीं सुभगप्रचारां मन्ये बिभर्षि महतीं मदरागशोभां। पादावनि प्रसृमरस्य कलेर्युगस्य प्रायेण सम्प्रति निवारयितुं प्रवेशम्। श्रीरङ्गसीम्नि तव शोणमणिप्रसूतः प्राकारमग्निमयमारभते प्रकाशः। लीलागृहान्तविहारिणि रङ्गनाथे लाक्षारसैररुणरत्नमयूखलक्षैः प्रायेण रञ्जयति पादसरोजयुग्मं सैरन्ध्रिकेव भवति मणिपादरक्षे। रङ्गेशितुर्विहरतो मणिपादरक्षे रत्यान्तरे सुमनस परिकीर्यमानाः। त्वद्पद्मरागकिरणच्चूरणाद् भजन्ते सन्ध्यातपान्तरिततारकपङ्क्तिलक्ष्मीं। रङ्गादिराजपदरक्षिणि बिभ्रतस्त्वां गङ्गातरङ्गविमले गिरिशस्य मौलौ। संवर्धयन्ति सहसा तव पद्मरागाः शैलात्मजाचरणयावकपङ्कलक्ष्मीं। शरणम् उपगतानां शर्वरीं मोहरूपां शमयितुम् उदयस्तान् मन्महे बालसूर्यान्। पदसरसिजयोगात् रङ्गनाथस्य भूयः परिणमदरुणैम्नः पादुके पद्मरागान्। हरिपदरुचिराणां पादुके तावकानाम् अरुणमणिगणानां नूनमर्धेन्दुमौलिः। प्रणति समयलग्नां वासनां एव दत्ते। कलमकनिशकान्ति स्पर्धिनीभिर्जटाभिः प्रतिविहरणमेते पादुके रङ्गभर्तुः पदकमलसगन्धाः पद्मरागास्वदीयाः तरुणतपनमैत्री मुद्वहद्भिर्मयूखैः स्थलकमलविभूतिं स्थापयन्त्यव्यवस्थाम् अयमनितरमोहान् रज्जयन् वीतरागान् अरुणमणिगणानान् तावकानां प्रकाशः मधुरिपुपदरक्षे मंशुजाज्वल्यमानः शलभयति जनानां शाश्वतं पापराशिं प्रचुरनिगमगन्धा पादुके रङ्गभर्तुः पदकमलसमृद्धिं प्रत्यहं पावयन्तः ददति शकलयन्तो घाटमन्तस्तमिस्रं समुचितमरुणत्वं तावका पद्मरागाः लाक्षालक्ष्मीं अदररुचके रङ्गिनः पादरक्षे वक्त्राम्बोजे मदपरिणतिं पद्मरागद्युतिस्ते कर्णोपान्ते किसलयरुचिं देवि सेवानतानां सीमन्ते च त्रिदश सुदृशां सौति सिन्दूरशोभाम् अरुणमनयस्त्ववैते हरिपदरागेण लब्धमहिमानः गमयन्ति चरणरक्षे द्युमनिगणं ज्योतिरिङ्गणताम् अरुणमनयस्त्ववैते हरिपदरागेण लब्धमहिमानः गमयन्ति चरणरक्षे द्युमनिगणं ज्योतिरङ्गणताम्। इति श्रीरङ्गनाथ पादुका सहस्रे पद्मरागपत्तदिः सप्तदशी।